श्रीकृष्णपरमात्मने नमः। अथ श्रीगीतामाहात्म्यं धरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणी प्रारब्धं भुज्यमानस्य कथं भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धं भुज्यमानोऽपि गीताभ्यासरतः सदा समुक्तलोके कर्मणा नोपलिप्यते महापापादिपापानि गीताभ्यासं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नलिनीदलमम्भसा। गीताया पुस्तकं यत्र तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाश्च ऋषयो योगिनः पन्नगाश्च ये गोपाला गोपिका वापि भवपार्षदैः सहायो जायते शीघ्रं यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि गीताश्रयोऽहं तिष्ठामि गीता मे चोत्तमं गृहं गीताज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहम् गीता मे परमा विद्या ब्रह्मरूपा न संशयः अर्धमात्राक्षरा नित्या स्वनिर्व्याच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनं वेदत्रयी परानन्द तत्त्वार्थज्ञानमञ्जसा योष्टादश जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं सलभते ततो याति परं पदं पाठे समर्थः सम्पूर्णे तदर्थं पाठमाचरेत् तदा गोदानजं पुण्यं त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत् एकाध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गुणो भूत्वा वसेच्चिरम् अध्यायश्लोकपादं वा नित्यं यः पठते नरः स याति नरकां यावत् मनुकालं वसुन्धरे गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीनेकं तदर्थं वा श्लोकानां यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवं गीतापाठसमायुक्तो मृतो मानुषतां व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां गीतेत्युच्चारसंयुक्तो म्रियमाणो गतिं लभेत् गीतार्थश्रवणासक्तो महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयो देहान्ते परमं पदम् गीतामाश्रित्य बहवो भूभुजो जनकादयः निर्धूतकल्मषा लोके गीतायाताः परं पदम् गीताया पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत् तस्य शमयेव ह्युदाहृतः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतियाप्नुयात् सूत उवाच माहात्म्यमेतद्गीताया मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत्। हरिः ओं तत्सत् इति श्रीवराहपुराणे गीतामाहात्म्यं सम्पूर्णं। हरिः ओं तत्सत्। सर्वं श्रीकृष्णार्पणमस्तु।